जातवेदसे सुनवाम सोममराधीयतो निदहातिवेदः सनः परिषदानि विश्वानादेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु तुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानभ्योऽस्माद्वस्तिभिर्दुर्गाणि विश्वाः पूरुष्य पृथ्वी बहुलानगुरुणे भवातोकाय तनयाय श्रियोः विश्वानि नो बुद्धः जातवेदस्सिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिमन्मनसा गुणानो अस्माकं बोध्यवितातनूनाम् प्रतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमासदस्तात् स नः परषदं दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकवीड्यो अध्वरेषु सनाच्चरोतानभ्यत्ससत्सि स्वाञ्चाग्ने तनुं प्रयस्मास्त्वभ्यं च सौभगमाय स्वः गोभिर्जुष्टमयिजो निषिक्तं तदेन्द्र विष्णोरनुसञ्चरेम नाकस्य पुष्टमभिसंवसानो वैष्णवीं लोक इहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ नमो श्री कनकदुर्गादेव्यै नमो नमः ॐ शान्तिः शान्तिः शान्तिः।